श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः। विष्णु शम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु। अधः पतन्ते सुविधां दधाना भासान्त एवं यततोऽच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः। विष्णु शम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु। अधः पतन्ते सुविधां दधाना भासान्त एवं यततोऽच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः। विष्णु शम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्।
सूर्यविष्णुशिवाशम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्त एवं यततोच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्करहेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्त एवं यततोच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्करहेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्त एवं यततोच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान्
शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीय ततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णुगणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु। अधः पतन्ते सुविधां दधाना भासान्त एवं यततोऽच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीय ततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णुगणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु। अधः पतन्ते सुविधां दधाना भासान्त एवं यततोऽच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीय ततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णुगणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु। अधः पतन्ते सुविधां दधाना भासान्त एवं यततोऽच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्।
कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णु शम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णु शम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णु शम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्।
श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णु शम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु। अधः पतन्ते सुविधां दधाना भासान्त एवं यततोऽच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णु शम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु। अधः पतन्ते सुविधां दधाना भासान्त एवं यततोऽच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णु शम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधानशूरान्
एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे सक्तौ च भेदो जगदादिहितेषु। अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः। विष्णु शम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयततोन् देवान् सेवावस्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्य विष्णु शिवा शम्भु विघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे सक्तौ च भेदो जगदादिहितेषु। अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः। विष्णु शम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयततोन् देवान् सेवावस्यान् कृपावतः। शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्य विष्णु शिवा शम्भु विघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे सक्तौ च भेदो जगदादिहितेषु। अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः। श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः। विष्णु शम्भु शिवासूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवासूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्।
नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहं सूर्यविष्णुशिवाशम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे सक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहं सूर्यविष्णुशिवाशम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे सक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे सक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य
गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्यहेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्करहेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः श्रीपञ्चदेवतार्पणमस्तु। श्रीपञ्चदेवतास्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन ऐशाम्बेनैकदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्यहेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्करहेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोहदायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयततोन् देवान् सेवावस्यान् कृपावतः शङ्करेण शिवाविष्णुगणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भुविघ्नराजाभिधानशूरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ च भेदो जगदादिहितेषु अधः पतन्ते सुविधां दधाना भासान्ते एवं यततोच्युताश्रमाः श्रीपञ्चदेवतार्पणमस्तु।